अस्मद्गुरुभ्यो नमः। श्रीलक्ष्मीनारायणाय नमः। श्रीयामुनिविरचितम् आलवन्दारस्तोत्रम् स्वादयन्निह सर्वेषां त्रय्यन्तार्थं सुदुर्ग्रहं स्तोत्रयामास योगीन्द्रस् तं वन्दे यामुनावयम्। नमो नमो यामुनाय यामुनाय नमो नमः। नमो नमो यामुनाय यामुनाय नमो नमः। नमो यामुनपादाब्ज रेणुभिः पावितात्मने विदिताखिलवेद्याय गुरवे विदितात्मने। नमो चिन्त्याद्भुताक्लिष्ट ज्ञानवैराग्यराशये नाथाय मुनये गाध भगवद्भक्तिसिन्धवे। तस्मै नमो मधुजिदङ्घ्रिसरोजतत्त्व ज्ञानानुरागमहिमातिशयान्तसीम्ने नाथाय नाथमुनयेऽत्र परत्र चापि नित्यं यदीयचरणौ शरणं मदीयम्। भूयो नमो परिमिताच्युतभक्तितत्त्व ज्ञानामृताब्धिपरिवाहशुभैर्वचोभिः लोकेऽवतीर्ण परमार्थसमग्रभक्ति योगाय नाथमुनये यमिनाम्बराय। तत्त्वेन यश्चिदचिदीश्वर तत्स्वभाव भोगापवर्ग तदुपाय गतिरुदारः सन्दर्शयन् निरमिमीतपुराणरत्नं तस्मै नमो मुनिवराय पराशराय। माता पिता इव तयस्तनया विभूतिः सर्वं यदेव नियमेन मदन्वयानाम्। आद्यस्य नः कुलपतेर्बकुलाभिरामम् श्रीमत्तदङ्घ्रियुगलं प्रणमामि मूर्ध्ना। यन्मूर्ध्नि मे श्रुतिशिरस्युच भाति यस्मिन् अस्मन्मनोरथपथः सकलः समेति। स्तोष्यामि नः कुलधनं कुलदैवतं तत् पादारविन्दमरविन्दविलोचनस्य। तत्त्वेन यस्य महिमार्णवशीकराणुः शक्यो न मातुमपि सर्वपितामहाद्यैः। कर्तुं तदीयमहिमस्तुतिमुद्यताय मह्यं नमोऽस्तु कवये निरपत्रपाय। यद्वाश्रमावधि यथामतिवाप्यशक्तः स्तौमेवमेव खलु तेऽपि सदा स्तुवन्तः। वेदाश्चतुर्मुखमुखाश्च महार्णवान्तः कोमज्जतुरनुकूला चलयोर्विशेषः। किं चैष शक्त्यतिशयेन नु तेन कम्प्यः स्तोतापितुस्तु
स्तुति कृतेन परिश्रमेण तत्र श्रमस्तु सुलभो मम मन्दबुद्धे ऋत्युद्यमो यमचितो मम चाब्जनेत्र नावेक्षसे यदि ततो भुवनान्यमूनि नालं प्रभो भवतु मे कुतः प्रवृत्तिः एवं निसर्गसुहृदि त्वयि सर्वजन्तोः स्वामिन्न चित्रमिदमाश्रितवत्सलत्वम् स्वाभाविकानमधिकातिशयेषित्रित्वम् नारायणत्वयि न मृष्यति वैदिकः कः ब्रह्मा शिवः सतमखः परमेश्वराणि वैतेऽपि यस्य महिमार्णमभिप्रुषस्ते कः श्रीश्रियः परमसत्त्वसमाश्रयः कः पुण्डरीकनयनः पुरुषोत्तमः कः कस्यायुतायुतशतैककलांशकांशे विश्वं विचित्रचिदचित्रविभागवृत्तम् वेदापहार गुरुपातकदैत्यपीडा त्यापद विमोचन महिष्ठफलप्रदानैः कोऽन्यः प्रजा पशुपति परिपातिकस्य पादोदकेन स शिवः स्वशिरोद्धृतेन कस्योदरे हरविरञ्चि मुख प्रपञ्चः को रक्षति मम जनिष्ठचकस्य नाभेः क्रान्त्वा निगीर्य पुनरुद्गिरति त्वदन्यः कः केन चैष परमानितशक्यशङ्कः त्वां शीलरूपचरितैः परमप्रकृष्ट सत्त्वेन सात्विकतया प्रबलैश्च शास्त्रैः प्राख्यातदैव परमार्थवेदां मतैश्च नैषासुरप्रकृतया प्रभवन्तु बोद्धुम् उल्लङ्घितत्रिविधसीमसमातिशायि सम्भावनं तव परिव्रडिमस्वभावम् मायाबलेन भवितापि निगूह्यमानं पश्यन्ति केचिदनिशं त्वदनन्यभावाः यदण्डमण्डान्तरगोचरं च यद् दशोत्तराण्या वर्णानि यानि च गुणाः प्रधानं पुरुषः परं पदं परात् परं ब्रह्म च ते विभूतयः वसीवदान्यो गुणवान् ऋजुः शुचिर् मृदुर्दयालुर्मधुरः स्थिरः समः कृतिकृतज्ञस्त्वमसि स्वभावतः समस्तकल्याणगुणामृतोदधिः उपर्युपर्यब्जभुवोऽपि पूरुषान् प्रकल्पते ये सतमित्यनुक्रमा गिरस्त्वदैकैकगुणावधीप्सया सदा स्थितानोद्यमतोऽतिशेरते
त्वदश्रितानां जगदोद्भवस्थितिः प्रणाश संसार विमोचनादयः भवन्ति लीला विधयश्च वैदिका त्वदीय गम्भीर मनोनुसारिणः नमो नमो मनसाति भूमये नमो नमो मनसैकभूमये नमो नमो नन्त महाविभूतये नमो नमो नन्त दयैकसिन्धवे न धर्मनिष्ठोऽस्मि न चात्मवेदी न भक्तिमास्त्वच्चरणारविन्दे अकिञ्चनोऽन्यगतिः शरण्यं त्वत्पादमूलं शरणं प्रपद्ये न निन्दितं कर्म तदस्ति लोके सहस्रशो यन्मया विधायि सोऽहं विपाकावसरे मुकुन्द क्रन्दामि सम्प्रत्यगतिस्तवाग्रे निमज्जतोऽनन्तभवार्णवान्तस् चिराय मे कूलमिमासि लब्धः त्वयापि लब्धं भगवन्निदानि मनुत्तमं पात्रमिदं दयायाः अभूतपूर्वं मम भावि किं वा सर्वं सहेमे सहजं हि दुःखं किन्तु त्वदग्रे शरणागतानां पराभवो नाथ न तेऽनुरूपः निराशकस्यापि न तव दुःसहे महेश हातुं तव पादपङ्कजम् रुषानिरस्तोऽपि शिशुस्तनन्धयो न जातु मातुश्चरणौ जिहासति तवामृतस्य दिनिपादपङ्कजे निवेशितात्मा कथमन्यदीक्षति स्थितेरविन्दे मकरन्दनिर्भरे मधुव्रतो नेक्षुरसं हि वीक्षते त्वदङ्घ्रिमुद्रीस्य कदापि केनचित् यथा तथा वापि सकृत्कृतोऽञ्जलिः तदैव मुष्णात्य शुभान्यशेषतः शुभानि पुष्णाति न जातु हीयते उदीर्ण संसारदवासु सुक्षणिं क्षणेन निर्वाप्य परां च निर्वृतिं प्रयच्छति त्वच्चरणारुणाम्बुज द्वयानुरागामृतसिन्धुशीकरः विलास विक्रांत परावरालयं नमस्य दार्ति क्षपणे कृतक्षणं धनं मदीयं तव पादपङ्कजं कदा नु साक्षात् करवाणि चक्षुषा कदा पुनः शङ्खरथाङ्गकल्पक ध्वजारविन्दाङ्कुशवज्रलाञ्छनम् त्रिविक्रमत्वच्चरणाम्बुजद्वयं मदीयमूर्धान्नमलङ्करिष्यति
विराजमानोज्ज्वलपीतवाससं स्मितातशिशूनसमामलक्षविं निमग्ननाभिं तनुमध्यमुल्लसत् विशालवक्षः स्थलशोभिलक्षणम् चकासतं ज्याकिणकर्कशैः शुभैः चतुर्विराजानुविलम्बभिर्भुजैः प्रियावतंसोत्पलकर्णभूषण लतालकावन्दविमर्दसंशिभिः उदग्रपीनां सविलं विकुण्डला लकावलीबन्धुर्कम्बुकन्धरम् मुखश्रियान्यकृतपूर्णनिर्मला मृतांशुबिम्बाम्बुरुहोज्ज्वलश्रियम् प्रबुद्धमुग्धाम्बुजचारुलोचनम् सविभ्रमभ्रूलतमुज्ज्वलाधरम् शुचिस्मृतं कोमलगण्डमुन्नसम् ललाटपर्यन्तविलम्बितालकम् स्फुरत्किरीटाङ्गदहारकण्ठिका मणीन्द्रकाञ्ची गुणनूपुरादिभिः रथाङ्गशङ्खासि गदाधनुर्वरैर्लसत्तुलस्यावनमालयोज्ज्वलम् चकर्थयस्या भवनं भुजान्तरं तव प्रियं धाम यदीयजन्मभूः जगत्समस्तं यदपाङ्गसंश्रयम् यदर्थमम्भोधिरमन्ध्यवन्धि च स्ववैश्वरूपेण सदानुभूतया व्यपूर्ववद्विस्मयमादधानया गुणेन रूपेण विलासचेष्टितैः सदा तवैवोचितया तव श्रिया तया सहासीनमनन्तभोगिनी प्रकृष्टविज्ञानवलैकधामनि फडामणिव्रातमयूखमण्डल प्रकाशमानोत्तरदिव्यधामनि निवासशय्यासनपादुकांशुको पधानवर्षात्तपवारणादिभिः शरीरभेदैस्तव शेषताङ्गतैर्यथोचितं शेषयितीरिते जनैः दासः सकामहनमासनं ध्वजो यस्ते वितानं व्यजनं त्रयीमया उपस्थितं तेन पुरोगरुत्मता त्वदङ्घ्रिसम्मर्दगृणाङ्कशोभिना त्वदीयभुक्तोज्झितशेषभोजिना त्वया निसृष्टात्मभरेण यद्यथा प्रियेण सेनापतिना निवेदितं तथानुजानन्तमुदारवीक्षणैः हताखिलक्लेशमलैस्वभावतस्त्वदानुकूल्यैकरसैस्तवोचितैः गृहीत तत्तत्परिचारसाधनैर्निसेव्यमाणं सचिवैर्यथोचितम् अपूर्वनानारसभावनिर्भर
प्रबुद्धया मुग्धविदग्धलीलया क्षणाणुवक्षिप्तपरादिकालया प्रहर्षयन्तं महिषीं महाभुजम् अचिन्त्यदिव्याद्भुतनित्ययौवन स्वभावलामैड्यमयामृतोदधिम् श्रियः श्रियं भक्तजनैकजीवितम् समर्थमापत्सखमर्थिकल्पकम् भवन्तमेवानुचरन् निरन्तरम् प्रशान्तनिःशेषमनोरथान्तरः कदाहमैकान्तिकनित्यकिङ्करः प्रहर्षयिष्यामि सनाथजीवितम् धिगशुचिमवनीतं निर्दयमामलज्यम् परमपुरुषयोऽहं योगवर्याग्रगण्ये विधशिवशनकाद्यैर्ध्यातमत्यन्तदूरम् तव परिजनभावं कामये कामवृत्तः अपराधसहस्रभाजनं पतितं भीमभवार्णवोदरे अगतिं शरणागतं हरे कृपया केवलमात्मसात् कुरु अविवेकधनान्धदिन्मुखे बहुधा सन्ततदुःखवर्षिणि भगवन् भवदुर्दिने पथः स्खलितं मामवलोकयाच्युत न मृषा परमार्थमेव मे शृणु विज्ञापनमेकमग्रतः यदि मे न दयिष्यसे ततो दयनीयस्तव नाथ दुर्लभः तदहं त्वदृतेन नाथवान् मदृते त्वं दयनीयवान् च विधिनिर्मितमेतदन्वयम् भगवन् पालय मास्मजीहपः वपुरादिषु योऽपि कोऽपि वा गुणदोषानि यथा तथाविधः तदयं तव पादपद्मयो रहमद्यैव मया समर्पितः मम नाथ यदस्ति योऽस्म्यहं सकलं तद्धि तवैव माधव नियतः स्वमिति प्रबुद्धधि रथवा किन्नु समर्पयामि ते अवबोधितवानि मां यथा मयि नित्यां भवदीयतां स्वयं कृपयैव मनन्यभोग्यतां भगवन् भक्तिमपि प्रयच्छ मे तव दास्य सुखैकसङ्गिनां भवने स्वत्वपि कीटजन्म मे इतरावसथे सुमास्म भूतपि मे जन्म चतुर्मुखात्मना सकृत्वदाकारमेलोकनाशया तृणीकृतानुत्तमभुक्तिमुक्तिभिः महात्मभिर्मामवलोक्यतां नय क्षणेऽपि ते यद्विरहोति दुःसहः न देहं न प्राणान् न च सुखमशेषाभिलषितम् न चात्मानं नान्यत् किमपि तव शेषत्वविभवात् बहिर्भूतं नाथ
क्षणमपि सहेयातु शतधा विनाशं तत्सत्यं मधुमथन विज्ञापनमिदं दुरन्तस्यानादेरपरिहरणीयस्य महतो विहीनाचारोऽहं नृपसुरशुभस्यास्पदमपि दया सिन्धो बन्धो निरवधिकवात्सल्यजलधे तव स्मारं गुणगणमितीक्षामि गतिभिः अनेक्षन्नप्येवं यदि पुनरितीक्षन्निवरजस्तमच्छन्नश्छद्मः स्तुतिवचनभङ्गिमरचयम् तथापीत्थं रूपं वचनमविलम्ब्यापि कृपया त्वमेवैवं भूतं धरणिधर्मे शिक्षय मनः पिता त्वं माता त्वं दयति तनयस्त्वं प्रियसुहृत् त्वमेव त्वं नेत्रं गुरुरपि गतिश्चापि जगतां त्वदीयस्त्वदवृत्त्यस्तव परिजनस्त्वद्गतिरहं प्रपन्नश्चैवं सत्यमपि तवैवास्मि हि वरः जनित्वाहं वंशे महति जगति ख्यातयशसां शुचीनां युक्तानां गुणपुरुषतत्त्वस्थितिविदां निसर्गादेव त्वच्चरणकमलैकान्तमनसा मधोधः पापात्मा शरणदनिमज्जामि तमसि अमर्यादः क्षुद्रश्चलमतिरसूया प्रसवभूः कृतघ्नो दुर्मानी स्मर परवशो वञ्चनपरः नृशंसः पापिष्ठः कथमहमितो दुःखजलधे रपारदोत्तीर्णस्तव परिचरेयं चरणयोः रघुवर यदभूस्त्वं तादृशो वायसस्य प्रणति इति दयालुर्यच्च चैत्यस्य कृष्णः प्रतिभवमपराधदुर्मुग्धसायुज्यदो भूर्वद किमुपदमार्गतस्य तेऽस्ति क्षमायाः ननु प्रपन्नः सकृदेवनाथ तवाहमस्मीति च याचमानः तवानुकम्प्य स्मरतः प्रतिज्ञां मदेकवर्ज्यं किमिदं व्रतं ते अकृतमत्वच्चरणारविन्द प्रेम प्रकर्षावधिमात्मवन्तं पितामहं नाथमुनिं विलोक्य प्रसीद मदवृत्तमचिन्तयित्वा यत्पदाम्भोरुहध्यान विध्वंस्ताशेषकल्मषः वस्तुतामुपयातोऽहं यामुनेयं नमामि तम् यत्पदाम्भोरुहध्यान विध्वंस्ताशेषकल्मषः वस्तुतामुपयातोऽहं
यामुनेयं नमामि तम्। इति श्री आलवन्दारस्तोत्रं सम्पूर्णम्। श्रीमन्नारायणाय नमः। लक्ष्मीनारायणाय नमः।